ततोऽपि रजायते विरज अत्पुरुषा सजात अखिल गच्छते पश्चाद्भूमे वदा पुरः तद्भूते वदा पुरः तस्माद्जातं सर्वं बृहतं समूलभूतं प्रसम्माचं पशुतातश्चके भायभ्या नारायणागमस्तज्जे तस्माद्जातं सर्वाहुतरचा सामानितज्गिरे छन्दाय सुतज्गिरे तस्माद्भाग्यतस्ता अजायत तस्मादस्ता अजायत हेतुकेश भवादतः गावः च गिरे अजायत तं जगं बहिषं पक्षं पुरुषं जागतमख्य तेन देवा अजयन्त साधवदक्षतजन्ते यत्पुरुषेण बृहचोदति धातुर्विकल्पयं मुखं किमासं किं बाहुं किमरं पादमुच्यते ब्रह्मणा सम्मुखात् बाहुरजरं कृतं पुरुतश्चत रसुविश्वपदं शुद्र अजायत चन्द्रमा मनसो जात चक्षुषश्च अजायत सुतास्वायुश्च प्राणश्च मुखादग्नि अजायत नाभ्या असदन्त्रिकं शश्रोतो समवर्तत पदभ्यं धुम्मेर्यसो सुतालोकम् अकपयं यत्पुरुषेण हविदेव जगन्मतरुतं वसन्तु साति भजाद्युष्मतेजो सरहवि सप्तासि ससाना परिधयति सप्तासि नगोत देवाय विघ्नं तन्मा अभ्यदयं पुरुषं पशुं यज्ञेन यज्ञवैदं तानि धर्माणि सकमान्यासं देहनाकं महिमानं सतं ददत्सुभे नान्दसन्ते देवा महामृत्युञ्जयाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् स्वाहा महामृत्युञ्जयाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् स्वाहा महामृत्युञ्जयाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् स्वाहा महामृत्युञ्जयाय नमः। ॐ त्र्यम्बकं यजामहे